श्रीमद्भागवतमहापुराणम् द्वितीयस्कन्धः अथ सप्तमोऽध्यायः। नारायणावतारस्तोत्रम्। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रौडीन्तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यन् तन्दंश्रयाद्रिमिव वज्रधरो ददार। जातो रुचिरजनयत्सूयमान्सुयज्ञ आकूतिसूनुरमरानथ दक्षिणायां लोकत्रयस्य महती महरद्यदार्तिं स्वायम्भुवी न मनुना हरिरित्यनूक्तः। जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समन्नवभिरात्मगतिं स्वमात्रे ऊचेययात्मशमलं गुणसङ्गपङ्कमस्मिन् विधूय कपिलस्य गतिं प्रपेदि। अत्रेरपत्यमभिकाङ्क्षतः तुष्टो दत्तो मयाहमिति यत् भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमापुरुभयी यदुहैहयाद्याः। तप्तन्तपो विविधलोकस्य सृक्षयामि आदौ सनात् स्वतपसस् स चतुस्सनोऽभूत् प्राकल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यक् जगादमुनयो यदचक्षतात्मन्। धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यान् नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपन् देव्यस्त्वनङ्गपृतना घटितुं न शीकुः। कामन्दहन्ति कृतिनो ननु रोषदृष्ट्या रोषन्दहन्तमुत ते न दहन्त्यसह्यम् सोऽयैयदन्तरमलं प्रविशन् बिभेति कामः कथन्नु पुनरस्य मनश्रयेत। विद्धस्तपत्न्युदितपत्त्रिभिरन्तिराज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्माद्ध्रुवगतिं गृणते
प्रसन्नो दिव्या स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वीनमुत्पथगतं द्विजवाक्यवज्र विप्लुष्टपौरुषभगन्निरये पतन्तम् त्रात्वार्थितो जगति पुत्रपदैचलेभिः दुग्धावसूनि वसुधा सकलानि येन नाभीरसा वृषभा ससुदेवि सूनुर्यो वै चचार समदृक् जडयोगचर्याम् यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकरणः परिमुक्तसङ्गः सत्रीममास भगवान् हयशीरशाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवुरुषती श्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधावमरदा नवयूथपाना मुन्मथ्नताममृतलब्धयादिदेवः पृष्ठेन कच्छपवपुर्विदधारगोत्रन् निद्राक्षणोद्रिपरिवर्तकशाणकण्डूः त्रैवेष्टपूरुभयः सनृसिंहरूपं कृत्वा भ्रमत् भ्रुकुटिदंष्ट्रकरालवक्त्रम् दैत्येन्द्रमाशु गदया विपतन्तमारा दूरौ निपात्य विददारनखैः स्फुरन्तम् अन्तःसरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्तार्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थश्रवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेयश्चक्रायुधः पतगराजभुजाधिरूढः चक्रेण नक्रवदन विनिपाट्य तस्मात् धस्ते प्रगृह्य भगवान् कृपयोजहार ज्याया
लोकान् विचक्रमैमान् यदथाधियज्ञः क्ष्मावामनेन जगृहे त्रिपदच्छलेन याच्यामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादशौच मापशिखा धृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्य दात्मानमङ्गशिरसा हरयेऽभिमेने तुभ्यै च नारदभृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगम् ज्ञानै च भागवतमात्मसतत्त्वदीपै यद्वासुदेवशरणाविदुरैजसैव चक्रै च दिक्ष्वविहतं दशसुस्त्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमो व्यदधात् स्वकीर्तिम् सत्ये त्रिपृष्ठ उशतीं प्रथयंश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुरुरुजां रुजराशुहन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुषास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मधृगुज्झितपथं नरकार्तिलिप्सु उद्धन्त्यसाववनिकण्टकमुग्रवीर्यस्त्रिसप्त कृत्वा उरुधार परश्वधीन अस्मत्प्रसाद सुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयितानुजाविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मादादुदधिरूढभयाङ्गवेपो मार्गं सपद्य रिपुरं हरवद्दिधक्षोः दूरे सुरुन्मथितरोषसुषोणदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहीन्द्रवाह दन्तैर्विडम्बितककुब्जुषऊढहासं
सद्यो सुभिः सह विनीष्यति दारहर्तुर्विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमिस्तुरेतरवरूथ विमर्दितायाक् क्लेशव्ययाय कलया सितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणैयदुलोकिकायास्त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गतान्तरगतेन दिवि स्पृशोर्वा उन्मूलनं त्वितर्थार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतोऽयपीतान् पालांस्त्वजीव यदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्व मुच्चाटयिष्यदुरगौ विहरन् हृदिन्याम् तत्कर्म दिव्यमिव यन्निशि निश्चयानन् दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यते व्रजमतो वसितान्तकालन् नेत्रे पिधाय सबलो नधिगम्य वीर्यः गृह्णीत यदुपबन्धममुष्यमाता शुल्बं सुतस्य न तु तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दै च मोक्ष्यति भयाद्वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अह्न्यापृतन् निशिशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपया रिरक्षुः धर्तोच्छिलीन्द्रमिव 7 दिनानि 7 वर्षो महीद्रमनघैककरे सलीलम् क्रीडन् वने निशि निशाकररश्मिगौर्याम् रासोन्मुखः कलपदायतमूर्छितेन उद्दीपितस्मररुजा व्रजभृद्वधूनां
हर्तुर्हरिष्यति शिरो धनदानुगस्य ये च प्रलम्बखरदर् दुरकेश्यरिष्टा मल्लेभकं स यवनाक् कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिबल्वलदन्तवक्त्र सप्तोक्षशम्बरविदूरथरुक्मिमुख्याः ये वामृधे समितिशालिन आतचापाक् काम्बोजमत्स्य कुरुकैकयसृजयाद्याः यास्यन्त्यदर्शनमलं बलपार्थभीमव्याजाह्वयेन हरिणा निलयन्तदीयम् कालेन मीलितधियामवमृश्य नॄणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं स हि सत्यवत्या वेदद्रुमौ विटपशो विभजिष्यति स्म देवद्विषान्निगमवर्त्मनि निष्ठितानां पूर्भिर्मयेन विहिता भिरदृश्यतूर्भिः लोकान् ज्ञतामतिविमोहमतिप्रलोभ वेषं विधाय बहुभाष्यत औपधर्म्यम् यर्यालयेष्वपि सतान् न हरेक् कथा स्युः पाखण्डिनो द्विजजना वृषलानृदेवाः स्वाहा स्वधा वषडितिः स्मगिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रजेशास् स्थाने च धर्ममखमन् वमरावनीशाः अन्ते त्वधर्महरमन् युवशासुराद्या मायाविभूतय इमाः पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनां कथमोर्हतीह यः पार्थिवान्यपि कविर्विममीरजांसि चस्कम्भयस्त्वरहसा स्खलता त्रिपृष्ठै यस्मात्त्रिसां यसदनादुरुकम्पयानम् नान्तविदां यहममि मुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतोपरेये गायन् गुणान् दशशताननादितीर्थ
शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकम् ते दुस्तरामतितरन्ति च देवमायान् नैषां ममाहमिति धीः श्वशृगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायाय यूयं भवश्च भगवानथ दैत्यवर्यः पत्नी मनो स च मनुश्च तदात्मजाश्च प्राचीनबर्हिर्विभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविदेहगाधि रघ्वम्बरीषसगरागयनाहुषाद्याः मान्धात्रलर्क शतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपः सौभर्युतं कशिभिदेवलपिप्पलाद सारस्वतो धवपराशरभूरिषीणाः येन्ये विभीषणहनूमदुपेन्द्रदत्त पार्थार्ष्टिषेण विदुरश्रुतदेववर्याः ते वै विदन्त्यतितरन्ति च देवमायाम् स्त्रीशूद्रहूणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षास्तिर्यग्जनापि किमुश्श्रुतधारणाये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यत् विदुरजस्रसुखविशोकम् सद्र्यङ्नियम्य यतयो यमकर्तहेति जयुस्वराडिव निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातु विगमेऽनुविशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यतेजः
ऋषयः सोऽयं ते विहितस्तात भगवान् विश्वभावनः समासेन हरिर्नान्य दन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्प्य वर्णय माया वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः। सर्वं श्रीनारायणार्पणमस्तु।